वर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरैरपि सर्वविघ्नच्युते तस्मै श्रीगणाधिपतये नमः। सर्वेषु कार्येषु समस्तदेशेषु शेषु कार्येषु तथेश्वरेश्वरः सर्वस्वरूपे भगवाननाथर्ममास्तु माङ्गल्याभिवृद्धे हरिः। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोर्भूतिर्ध्रुवाणे धर्मधर्मम अनन्याचिन्तयन्तो मां ये जनाः पर्यवासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। सर्वमङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षो मङ्गलं गरुडध्वजः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके